नमो भगवते रुद्राय नमस्ते रुद्रमन्यममुतो दैहते नमः नमस्ते अस्तुधन्वने बाहुभ्यामुदते नमः या जगिषुः शिवतमा शिवं बभूवते धनुः शिवा शरव्याजातपतजानो रुद्रमृडजा या ते रुद्रशिवा तनूरघोरापापकाशिनी यजानस्तनुभाषन्तमजादिविशन्ताभिचाकशीः यामिषुञ्जिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाञ्जिरित्रतां कुरु माहि पुंसेः पुरुषं जगत् शिवेन वचसाद्वाजिरिषाच्छा वदामसि यथा नः सर्वविद्जगदयक्ष्मकुं सुमना असत् अध्यवोचदधिभक्ता प्रथमो दीप्योऽभिषते अहेगश्च सर्वास्ताम्रो अर्णमुतमभ्रुः सुमङ्गलः ये चैवागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशाखं हेम धीमहे असौ यो वसन्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नदः रजः उतैनं विश्वा भूतानि सदृष्टो मृडजातिनः नमो अस्तु नीलग्रीवाय ओम नमो भगवते रुद्राय नमस्ते रुद्रमन्यवभूतो दैषवे नमः नमस्ते अस्तु धन्मने बाहुभ्यामुदते नमः या तगिषुः शिवतमा शिवं बभूवते धनुः शिवा शरव्याजातपतजानो रुद्रमृडजा या ते रुद्रशिवा तनूरघोरापापकाशिनी यजानस्तनुभाषन्तमजाजिरिशन्ताभिचाकशीः यामिषुञ्जिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाञ्जिरित्रतां कुरु माहि पुंसेः पुरुषं जगत् शिवेन वचसा त्वाजिरिषाच्छा वदामसि यथा नः सर्वविद्जगदयक्ष्मकुं सुमना असत् अध्यवोचदधिभक्ता प्रथमो दैव्योऽभिषक् अहेगुश्च सर्वान् जम्भजन् सर्वाश्च जातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये चैमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशाखं खेडधीमहे असौ यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदः रजः उतैनं विश्वा भूतानि सदृष्टे उभाभ्यामुदते नमो बाहुभ्यान्तपधन्मने परिते धन्मनो हेतिरस्मान् वृणक्तु विश्वतः अथो जयिषुभिस्तभारे अस्मन्निधे हितम् नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय कृषीमते पथीनां पतये नमो नमो बभ्रुषाय व्याधिनेन्नानां पतये नमो नमो हरिकेशायोमवीगिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राजातताविने क्षेत्राणां पतये नमो नमः सूतायाहन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रणे वानिजाय कक्षाणां पतये नमो नमो भवन्तये वारिवस्कृताय उषधीनां पतये नमो नमो उच्चैर्घोषाणां क्रन्दयते भक्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निर्व्याधिनः व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिने इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः श्रिकाभिभ्यो निघागुं सद्भ्योमुष्णतां पतये नमो नमो शिवभ्यो नत्पञ्चरभ्यः प्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमद्भ्यो धन्वाभिभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आजत्सद्भ्यो विशतभ्यश्च वो नमो नमोऽस्यभ्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यः शनानेभ्यश्च वो नमो नमः स्वपद्भ्यो जागृद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नमः व्याधिनीभ्यो विद्यन्तीभ्यश्च वो नमो नमः उकणाभ्यस्त्रगुंहनीभ्यश्च वो नमो नमः कृत्सेभ्यो कृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमः
गणेभ्यो गणपतिभ्यस्तमो नमो नमो विरूपेभ्यो विश्वरूपेभ्यस्तमो नमो नमो महद्भ्यः क्षुल्लकेभ्यस्तमो नमो नमो रथिभ्यो रथेभ्यस्तमो नमो नमो रथेभ्यो रथपतिभ्यस्तमो नमो नमः सेनाभ्यः सेनानिभ्यस्तमो नमो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यस्तमो नमो नमः दक्षभ्यो रथकारेभ्यस्तमो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यस्तमो नमो नमः कृषकृभ्यो धर्मकृभ्यस्तमो नमो नमो मृगजभ्यश्वरिभ्यश्च नमो नमः श्रभ्यश्वपतिभ्यस्तमो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युत्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो दिशाय च शिपिविष्टाय च नमो मेढुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्रिजाय च प्रथमाय च नमः आशवे च अधिराय च नमः शीघ्रिजाय च शीघ्राय च नमः ऊर्ण्याय च विस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय चापकल्भाय च नमो जघन्याय च बुद्धिजाय च नमः सोऽभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमो गुरुपर्याय च कृन्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च श्रुताय च नमः शूराय च विभिन्नते च नमो वर्मणे च मनोथिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हन्याय च नमो धन्नवे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च यशुधिपते च नमस्ते श्रेणवे च युधिने च नमस्तायुधाय च सुधन्वने च नमः स्तुत्याय च अध्याय च नमः काव्याय च नीत्याय च नमः सूत्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च भट्याय च नमो वृष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्रियाय च तप्याय च नमो वात्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय च नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय च लाद्याय च नमः षष्ट्याय च फेन्याय च नमः सिगत्याय च प्रभाज्याय च नमः गिरिन्याय च प्रपथ्याय च नमः किकुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्थले च नमो गोष्ठ्याय च कृत्याय च नमस्तत्याय च गैत्याय च नमः कात्याय च गक्वरेष्ठाय च नमो करदन्याय च निवेष्ट्याय च नमः पावं सप्त्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च सूर्याय च नमः पर्ण्याय च पर्णशब्द्याय च नमो पुगतमानाय च भिभ्यते च नमः आख्यते च प्रख्यते च नमो वह्किलिकेभ्यो देवानां हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्मत्येभ्यो नमः आनर्हतेभ्यो नमः आमीवत्येभ्यः द्रावे अन्धस्पदे दरिद्रन्नीललोहिता येषां पुरुषाणाम् येषां पशूनाम् अभेर्मा रोमो देषां किञ्चनाममते याते रुद्रशिवा तनुः शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी न जानो मृडजीवसे इमागुं रुद्राज तपसे कपर्दिने खगद्वीराज प्रभरामहे मतिम् यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतनो मयस्कृति क्षेत्रीराज नमसा विधेमते यच्छञ्चयोश्च मनुरायुजे पिता तदश्यामतवरुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मानमुक्षन्तमुतमानमुक्षितं मानोपति पितरं मोदमातरं प्रजामानस्तनुवो रुद्ररीर्षः मानस्तोके तदजयमान आयुषिमानो गोषमानो अश्वेषु रीर्षः वीरान्मानो रुद्रभावितोपधीर्घविड्डुन्तो नमसा विधेमते आराध्ये गोन्धमुतपूरुषघ्ने क्षिद्वीराजसुन्दमस्तेते अस्तु दक्षाचनो अधिजदेव ब्रूज्यधाचरधर्मयच्छद्विवरहाः श्रुतं गर्जसदञ्जुमानं मृगन्न भीममुपहत्रमुग्रं
मृडाचरित्रे रुद्रस्तवानो उन्यन्ते अस्मिन् निपपन्तु सेनाः परिणो रुद्रस्य हेतरुणक्तपरित्रेणस्य अवस्थिरामखवद्भ्यस्तनुष्यमेध्वस्तोकागतवजाय मृडजा मेधुष्टमशिवतमशिवो नः सुमना भव परमे वृक्षायुधन्यधाजकृत्यं वसानमाचरविना कम्बिभ्रदागहि विकीरितविलोहित नमस्ते अस्तु भगवः शास्त्रे जगद्रगं हेतजोषमत्मन्यपवन्तुताः सहस्राणि सहस्रधामाहुवोस्तव हेतजः तासामीशाना भगवः पराचीनां मुखाकृति सहस्राणि सहस्रशोजे रुद्रा अधिभूम्नाम् एढाकुं सहस्रजोचने मधन्वाणि तन्वसि अस्मिन् महत्यर्नमे अन्तरिक्षे भवा अधि नीलग्रीवा श्रीगन्धाः श्रवाधः क्षमाचराः नीलग्रीवा श्रीगन्धादिवगुं रुद्रावपश्रिताः ते वृक्षेण तस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कपर्दिनः ये अन्नेषु विद्यन्ति पात्रेषु पिबतोजनान् ये पचाम्बचर्क्षणेलसदायुद्युधः ये तीर्थानि प्रचरन्ति सुगावद्दोरिषञ्जिनः ये तावन्तश्च भोजागुंसश्च दिशो रुद्रावितस्थिरे एढाकुं सहस्रजोचने वधन्वानि तन्मसि नमो भगवते रुद्राय नमस्ते रुद्रमन्यममुतो दह्यते नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः या दगिषुः शिवतमा शिवं बभूवते धनुः शिवा शरव्याजातपतजा नो रुद्रमृडजा या ते रुद्रशिवा तनूरघोरापापकाशिनी यजानस्तनुभाषन्तमजादिरिशन्ताभिचाकशीः यामिषुञ्जिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाञ्जिरित्रतां कुरु माहि पुंसेः पुरुषं जगत् शिवेन वचसाद्वाजिरिषाच्छा वदामसि यथा नः सर्वविज्जगदयक्ष्मकुं सुमना असते अध्यवोचदधिभक्ता प्रथमो दैव्योऽभिषक् अहेगश्च सर्वास्ताम्रो अर्णमुदमभ्रुस्सु मङ्गलः ये चैवागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशाखं हेम धीमहे असौर्यो वसन्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नदः ऋजः उतैनं विश्वा भूतानि सदृष्टो मृडजातिनः नमो अस्तु नीलग्रीवाय ओम नमो भगवते रुद्राय नमस्ते रुद्रमन्यवमुतो दैषवे नमः नमस्ते अस्तु धन्मने बाहुभ्यामुदते नमः या दगिषुः शिवतमा शिवं बभूवते धनुः शिवा शरव्याजातपतया नो रुद्रमृडया या ते रुद्रशिवा तनूरघोरापापकाशिनी यजानस्तनुभाषन्तमजाजिरिशन्ताभिचाकशीः यामिषुञ्जिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाञ्जिरित्रतां कुरु माहि पुंसेः पुरुषं जगत् शिवेन वचसात्वाजिरिषाच्छा वदामसि यथा नः सर्वविज्जगदयक्ष्मकुं सुमना असत् अध्यवोचदधिभक्ता प्रथमो दैव्योऽभिषक् अहेगुश्च सर्वान् जम्भजन् सर्वाश्च जातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुस्सु मङ्गलः ये चैमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशाखं खेदधीमहे असौ योपसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदः ऋजः उतैनं विश्वभूतानि सदृष्टे उभाभ्यामुदते नमो बाहुभ्यां तपधन्मने परिते धन्मनो हेतिरस्मान् मृणक्तु विश्वतः अथो जयिषुभिस्तभारे अस्मन्निधेहितम् नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय कृषीमते पथीनां पतये नमो नमो बभ्रटाय व्याधिनेन्नानां पतये नमो नमो हरिकेशायोमवीगिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राजातताविने क्षेत्राणां पतये नमो नमः सूतायाहन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रणे वानिजाय कक्षाणां पतये नमो नमो भवन्तये वारिवस्कृताय उषधीनां पतये नमो नमो उच्चैर्घोषाणां क्रन्दयते भक्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः
नमः सहमानाय व्याधिनः व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिने इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमस्त्रिकाभिभ्यो जिघागुं सद्भ्योमुष्णतां पतये नमो नमो शिवभ्यो नत्पञ्चरभ्यः प्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमद्भ्यो धन्वादिभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आदित्सद्भ्यो विसर्जभ्यश्च वो नमो नमोऽस्यभ्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यश्च दानेभ्यश्च वो नमो नमः स्वपद्भ्यो जागृद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्योऽष्टपतिभ्यश्च वो नमः नमः व्याधिनीभ्यो विद्यन्तीभ्यश्च वो नमो नमः उकणाभ्यस्त्रगुंहतीभ्यश्च वो नमो नमः कृत्सेभ्यो कृत्सपतिभ्यश्च वो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमः रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रिभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमः दक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः कुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः विषुकृभ्यो धर्मकृभ्यश्च वो नमो नमो मृगजभ्यः शनिभ्यश्च वो नमो नमः श्रभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युत्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो दिशाय च शिपिविष्टाय च नमो मेढुष्टमाय च इषुमते च नमो ह्रस्वाय च वामनाय च नमो